नमस्कार मित्राणि शुभसन्ध्या। काण्ट्राक्ट् टीचर् 20-21 वर्षस्य संस्कृतविद्यार्थीनां कृते संस्कृतशिक्षणविधीनां सन्दर्भात् पुनश्च एकस्य अभ्यासप्रश्नपत्रम् अद्य वयम् आनीतवन्तः। अद्य वयं पुनश्च इतोपि प्रश्नानाम् अभ्यासं कुर्मः। भवन्तः अपि स्वस्य मूल्याङ्कनं कुर्वन्तु। भवन्तः कियत् आनयन्ति अभ्यासप्रश्नपत्रसन्दर्भात् तदपि भवन्तः कामेण्ट् बाक्स् मध्ये लिखन्तु। तर्हि इदानीं प्रारम्भं कुर्मः। प्रथमः प्रश्नः अस्ति व्याकरणसन्दर्भात् पच् धातोः लुट् प्रथमपुरुषे बहुवचने किं भवति? पच् धातोः लुट् प्रथमपुरुषबहुवचने किं भवति? प्रक्ष्यन्ति, पचिष्यन्ति, पक्ष्यन्ति, पच्यन्ति। चत्वारः विकल्पाः सन्ति। पच् अर्थात् भोजननिर्माणार्थमेव बोधयति। अत्र पच् पाककार्यम् इति भवति। पश्यामः इदानीं पच् धातु लुट् लकार किम् अस्ति? पच् धातु लुट् लकार पक्ष्यति, पक्ष्यति, पक्ष्यतः, पक्ष्यन्ति, पक्ष्यसि, पक्ष्यथः, पक्ष्यथः, पक्ष्यामि, पक्ष्यावः, पक्ष्यामः। प्रश्नः किम् आसीत्? लुट् धातोः पच् धातोः लुट् लकार प्रथमपुरुष बहुवचनम्। इदानीं प्रथमपुरुष बहुवचनं किं भवति? पक्ष्यन्ति। अतः अत्र समीचीनम् उत्तरं भवति पक्ष्यन्ति इति भवति। अवगतम्? इदानीम् अग्रे गच्छामः द्वितीयं प्रश्नं प्रति। जनिकर्तुः प्रकृति सूत्रानुसारेण वाक्यरचना अस्ति। एकं सूत्रम् अस्ति पञ्चमी विभक्ति अपादानकारके जनिकर्तुः प्रकृतिः अर्थात् यस्मात् जायते तत्र पञ्चम विभक्ति भवति। यथा हिमालयात् गंगा जायते, पुष्पात् फलं जायते। एवं प्रकारेण यस्मात् एव जातं भवति तत्र एव पञ्चम विभक्ति भवति। तथैव अत्र चत्वारः विकल्पाः सन्ति। प्रथमविकल्पः ब्रह्मणः प्रजा प्रजायन्ते, ब्रह्मणा प्रजा प्रजायन्ते, ब्रह्मणि प्रजाः प्रजायन्ते, ब्रह्मणं प्रजाः प्रजायन्ते। इदानीं सम्यक् वाक्यं किं भवन्तः अपि स्वयं चाट् बाक्स् मध्ये अथवा कामेण्ट् बाक्स् मध्ये अपि लिखितुम् अर्हन्ति। प्रारम्भिकसमये पश्यन्तु ब्रह्मण शब्दस्य पञ्चमविभक्ति किं भवति? ब्रह्मणः। ब्रह्मणः प्रजा प्रजायन्ते इति एतद् अत्रैव शुद्धम् उत्तरं भवति। ब्रह्मणः प्रजा प्रजायन्ते इति। अग्रिमं प्रश्नं प्रति गच्छामः। पाणिनीयसूत्रानुसारेण स्वरवर्णाः कति सन्ति? वयं सर्वे जानीमः यत् अस्माकं पाणिनी सन्ति एव। अष्टाध्यायीग्रन्थस्य रचयिता महर्षि पाणिनि। तस्य मतानुसारेण कियत् वर्णाः कियत् स्वरवर्णाः सन्ति? 21, 22 अथवा 20, 21, 11, 13, 9, 11। इतः एकं विषयं वयं ज्ञातुं पारयामः यत् पाणिनिमतानुसारेण स्वरवर्णानां संख्या निर्धारिता नास्ति इति। यथा एकः अधिकम् अस्ति अथवा एकं न्यूनं भवति। अतः इदानीं पश्यन्तु पाणिनीयशिक्षानुसारेण स्वरवर्णाः कति सन्ति? अत्र समीचीनं विकल्पः भवति 21 अथवा 22 इति। समीचीनं विकल्पः भवति 21 अथवा 22। ते च के इदानीं वदामि। चत्वारः हर्षस्वरः यथा अ, इ, पुनश्च उ, ऋ। एते चत्वारः हर्षस्वरः। अनन्तरं दीर्घस्वरः आ, दीर्घै, दीर्घौ, ऋ, पुनश्च ए, ऐ, ओ, औ। 8। इतोपि प्लुतवर्णे अपि तथैव व्यवहारं भवन्ति। यथा आ, इ प्लुत, उ प्लुत। एवं प्रकारेण पुनः ते च सन्ति 8। इतोपि कुत्रचित् लृ इति वर्णं प्लुतवर्णम् इति अपि केचन वदन्ति। अतः अनेन प्रकारेण 22 भवति। यथा पुनश्च किञ्चित् स्पष्टतां करोमि। ह्रस्वस्वरः 4, दीर्घस्वरः 8, पुनश्च प्लुतवर्णः 8। इतोपि अत्र ह्रस्वस्वरः 4, अत्र ह्रस्वस्वरः भवन्ति 5। क्षम्यताम्, अत्र ह्रस्वस्वरः भवन्ति 5। अ, इ, उ, ऋ, लृ। एते 5 भवन्ति। अनन्तरम् 8, 8 एवं प्रकारेण भवन्ति। अतः पाणिनीयशिक्षानुसारेण स्वरवर्णानां संख्या भवति 21 अथवा 22। अग्रिमं प्रश्नं
अग्रिमः प्रश्नः पद्यसन्दर्भात् एव अस्ति। यदस्माकम् अपठितगद्यांश अथवा पद्यांश आगच्छति तस्मात् सन्दर्भात् एव अस्ति। सामान्यरूपेण श्लोकः वर्तते, अहं केवलं श्लोकं पठामि, अनन्तरं प्रश्नोत्तराणाम् अभ्यासं कुर्मः। तस्य स्थित्वा कथमपि पुरः कौतुकामधानहेता रत्नवाष्पश्चिरम् अनुचरो राजराजस्य दध्यौ मेघालोके भवति सुखिनो अपि अन्यथा ब्रुति चेतः कंठश्लेष प्रणयिनी जने किं पुनः दुरस्थे। श्लोकः अयं मेघदूतसन्दर्भात् एव अस्ति। मेघदूतं वयं सर्वे जानीमः, मेघदूतसन्दर्भात् एव अयं श्लोकः अस्ति। प्रायतः श्लोकः रघुवंशम् अथवा मेघदूतसन्दर्भात् आगच्छति। कश्चनपि उक्तवान् मेघदूतसन्दर्भात् अपि प्रश्नः आनयन्तु, अतः अद्य वयं मेघदूतसन्दर्भात् प्रश्नान् आनीतवन्तः। राजराजस्थ अर्थनिर्णयं कुरुत। यत् पद्ये राजराजसः इति शब्दः अस्ति तस्य शब्दस्य अर्थं वदतु। कुबेरस्य, मेघस्य, इन्द्रस्य, यज्ञस्य राजराजस्थ शब्दस्य अर्थं किम्? ये उत्तरं जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। राजराजस्थ अर्थं भवति कुबेरस्य। कुबेर इति शब्दस्य पर्यायवाची शब्दः भवति राजराजस्थ। तथैव अग्रे गच्छामः। श्लोकः मेघदूतसन्दर्भात् एव अस्ति। प्रश्नः अस्ति अत्र स्थित्वा प्रकृतिप्रत्ययं लिखत। श्लोके एकस्मिन् पदे एव लिखितमस्ति स्थित्वा। स्थित्वा इति पदस्य प्रकृतिप्रत्ययं किं भवति? स्थिजुक्तत्वा, स्थाजुक्तत्वा, स्थाजुक्तत्वा, स्थाजुक्तल्यप्। अत्र समीचीनविकल्पः भवति स्थाजुक्तत्वा स्थित्वा। यथा स्थिजुक्तत्वा इति स्ति इति धातुः एव नास्ति, स्थाजुक्तत्वा त्वा इति प्रत्ययः नास्ति, स्थाजुक्तल्यप् ल्यप् इति योगेन स्थित्वा इति न भवति। अतः सम्यक् उत्तरम् अत्र भवति स्थाजुक्तत्वा स्थित्वा। इदानीं पुनश्च वयम् अग्रिमं प्रश्नं प्रति गच्छामः। प्रश्नः अस्ति पुनः दूरस्थन्ते सन्धिविच्छेदं कुरुत। एकः पदः अस्ति पुनः दूरस्थन्ते सन्धिविच्छेदं किं भवति? पुनः युक्त दूरस्थते, पुनः दूरस्थते थे इति आगच्छति। पुनः दूरस्थन्ते, पुनः दूरस्थन्ते। अत्र समीचीनं विकल्पं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। पुनः दूरस्थते इत्येव अत्र समीचीनं विकल्पं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। तस्य इति पदस्य सकारणविभक्तिं निर्णयं कुरुत। वाक्ये एकं पदमस्ति तस्य इति। तस्य इति पदस्य सकारणविभक्तिं च निर्णयं करोतु। सम्बन्धे पञ्चमी, शेषे षष्ठी, कृद्योगे षष्ठी, पुनः शब्दयोगे षष्ठी। कस्मात् कारणात् तस्य इति शब्दस्य षष्ठीविभक्तिं भवति एकवारम् अत्र निश्चितं करोतु इति वदति। उत्तरं ये जानन्ति ते अत्र कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। सामान्यरूपेण यदि पुनः पृच्छति चेत् किं पृच्छति तस्य इति पृच्छति चेत् वयं तस्य सम्बन्धे षष्ठी इति लिखितुम् अर्हामः। यतोहि श्लोके एतद् वाक्यम् अस्ति, अतः अस्माकं द्रष्टव्यं कुत्र न श्लोकम् एकवारं पुनश्च द्रष्टव्यं। श्लोके कुत्र तस्य इति पदस्य प्रयोगः भवति इति एकवारं। श्लोके प्रथमे एव तस्य इति पदस्य प्रयोगः अभवत्। इदानीं भवन्तः द्रष्टुं पारयन्ति तस्य इति अत्र प्रारम्भिकसमये प्रयोगः अभवत्। इदानीं प्रश्नं प्रति गच्छामः। प्रश्ने किमस्ति पश्यामः एकवारम्। अत्र समीचीनं विकल्पः भवति पुनः शब्दयोगे षष्ठी। यतोहि वाक्ये पुनः इति शब्दस्य प्रयोगः अभवत्, तस्मात् कारणात् अत्र पुनः शब्दयोगे षष्ठी इति भवति। अग्रिमः प्रश्नः अनुचरः सविग्रहं वाक्यं सविग्रहम् समासनाम लिखत। अनुचर इति शब्दस्य किमस्ति समासनाम किम् भवति एकवारं लिखतु। यथा अनुचरति इति अनुचरः अथवा चरस्य पश्चात् अव्ययभाव, अनुचरः षष्ठी तत्पुरुष, अनुगतः चरः यस्य सा बहुव्रीहि। इदानीं भवन्तः स्वयमपि एतस्य उत्तरं कामेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। अनुचरति इति अनुचरः उपपद तत्पुरुषसमासः भवति। ये उत्तरं जानन्ति ते लिखितुम् अर्हन्ति। अत्र सम्यक् उत्तरं भवति अनुचरति इति अनुचरः। प्रायः प्रथमविकल्पः एव समीचीनं भवति। अनुचरति इति अनुचरः।
अग्रिमं प्रश्नं प्रति गच्छामः। ताल्वादीषु संभागेषु अधोभागे निष्पन्न अच् कीदृशः संज्ञा भवति? तालु आदि संभागात् निष्पन्नः पदः भवति, अधोभागात् निष्पन्न पदः भवति। यः वर्णः अच् अर्थात् स्वरवर्णः, यः स्वरवर्णः किं निष्पन्नः भवति स स्वरवर्णः भवति अनुदातः। उदात्त अर्थात् अतः अत्र समीचीनं विकल्पः भवति अनुदातः इति। नाम अनुदातवर्णाः एव तालु आदिषु संभागेषु एव उत्पन्नाः भवन्ति। अष्टाध्यायी अपरनाम कः? अष्टाध्यायी इति यः ग्रन्थः अस्ति अस्माकं संस्कृतव्याकरणपाठनाय, तादृशस्य ग्रन्थस्य अपरनाम किमस्ति? वार्तिकमाला, सपादसप्तपदी, शपपदी, महाभाष्य। कालिदास विश्वे प्रसिद्धः अस्ति स्वस्य व्याकरणपुस्तकनिमित्तं, किन्तु तस्य व्याकरणपुस्तकं यदस्ति अष्टाध्यायी, तस्य अष्टाध्यायी पुस्तकस्य अन्यनामं किम् अस्ति? अष्टाध्यायी पुस्तकस्य अन्यनाम भवति सपादसप्तपदी। ये न जानन्ति ते अपि कामेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति, यतोहि सपादसप्तपदी अष्टाध्यायी अर्थात् अष्टानाम् अध्यायानां प्रयोगः यत्र भवति अथवा अष्ट अध्यायाः यत्र सन्ति तदेव वर्तते अष्टाध्यायी, किन्तु तत्र प्रयोगदृष्ट्या प्रायः सार्धसप्त अध्यायाः एव प्रयोगेषु दृश्यन्ते, अतः तस्य नाम केषुचित् स्थानेषु सपादसप्तपदी इति अपि व्यवहारं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। अनुनासिकवर्णानां संख्या का? 5, 9, 3, 2। 5, 9, 2, 3, 2। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। प्रारम्भिकसमये जानीमः अनुनासिकवर्णाः के सन्ति। अनुनासिकवर्णाः सन्ति व, न्य, ण, न, म। एते सर्वे भवन्ति पञ्च एव अनुनासिकवर्णाः, अतः अत्र शुद्धम् उत्तरं भवति पञ्चः इति। अतः शुद्ध उत्तरं किं भवति? पञ्चः इति। ते के च यदि कदाचित् परीक्षासु प्रश्नाः आगच्छन्ति निम्नोक्तेषु के अनुनासिकवर्णाः सन्ति तर्हि तत्रापि वयं लिखितुम् अर्हामः व, न्य, ण, न, म। अग्रिमं प्रश्नं प्रति गच्छामः। प्रायतः एतस्य प्रश्नस्य अपि समाधानम् अभवत् इति चिन्तयामि। स्वरवर्णानाम् अभ्यन्तरप्रयत्नः भवति। ये अस्माकं स्वरवर्णाः सन्ति तेषाम् अभ्यन्तरप्रयत्नः भवति। वृत्तं, क्षम्यतां, संवृतं, स्पष्टं, विवृतम्, ईषद्विवृतम्। ये उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये अपि लिखितुम् अर्हन्ति। स्वरवर्णानाम् अभ्यन्तरप्रयत्नः भवति वृत्तं, स्पष्टं, विवृतम्, ईषद्विवृतम्। अत्र सम्यक् उत्तरं भवति विवृतम् इति। एतस्य प्रश्नस्य सम्यक् उत्तरं भवति विवृतम्। स्वरवर्णानाम् अभ्यन्तरप्रयुक्तः भवति विवृतम्। अग्रिमं प्रश्नं प्रति गच्छामः। डेस् बालिकाः तत्र पठन्ति? 4 विकल्पाः सन्ति। 4, 4, 4, पुनश्च 4 इति अपि एकम् अस्ति। अतः अयं प्रश्नः विशेषणसन्दर्भात् एव अस्ति इति अपि वक्तुम् अर्हामः। स्त्रीप्रत्ययसन्दर्भात् अस्ति इति अपि वक्तुं शक्नुमः। बालिकाः तत्र पठन्ति। 4 विकल्पाः 4, 4, 4, पुनश्च 4 इति दीर्घैकारः अस्ति। उत्तरं ये जानन्ति ते कामेण्ट् बाक्स् मध्ये लिखन्तु। अत्र समीचीनः विकल्पः भवति 4 इति। संख्यावाचकशब्दानां किञ्चित् स्त्रीरूपं वदामि। 1, 1, 2, 2 इति भवति। 3, 3, 3, 3। 1 इति पुल्लिङ्गे अस्ति। एकं क्षणम्। 1 पुल्लिङ्गे, स्त्रीलिङ्गे 1। तथैव 2, 2, 3। अत्र क्षम्यतां, तथापि न गच्छति एव। 3, 3, 3, 3, 3, 3। पुनस्तथैव 4, 4, 4। पुल्लिङ्गे 4 भवति, पुनश्च स्त्रीलिङ्गे 4 इति समीचीनम् अस्ति, येषाम् अस्ति। पुनश्च अन्तिमम् अस्ति 4, 4, 4, 4। अतः अत्र समीचीनविकल्पः भवति
चत्वारि इति चतस्रः इति क्षम्यतां चतस्रः बालिकाः तत्र पठन्ति इति शुद्धं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। परितः इति पदस्य योगेन किं रूपं भवति? अर्थात् यद् वयं परितः इति पदं व्यवहारं कुर्मः संस्कृतव्याकरणे, सः पदः केन सह सम्बन्धितः भवति? एतदनुगुणं वाक्यं पश्यामः। सूर्येण परितः, शुद्धमस्ति वा? सूर्यं परितः, सूर्यस्य परितः, सूर्यस्त परितः, परितः सूर्यस्य परितः। सूर्य तु न भवति, सूर्यः इति भवति। सूर्येण परितः, सूर्यं परितः, सूर्यस्त परिसः परितः, सूर्यस्य परितः। उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। अत्यन्तः सरलः प्रश्नः एव वर्तते। सूर्यं परितः एव भवति अत्र सम्यक् उत्तरं, यतोहि परितः इति शब्दस्य योगे सर्वदा पूर्वपदं द्वितीयविभक्ति भवति। अग्रिमः प्रश्नः संस्कृत शिक्षणसन्दर्भात् एव अयं प्रश्नः अस्ति। गृहकार्यस्य प्रमुखम् उद्देश्यं किम्? वयं यत् छात्राणां कृते गृहकार्यं दद्मः तस्य प्रमुखम् उद्देश्यं किम् अस्ति? छात्रः गृहं गत्वा कार्यरतः भवेत्, पुनश्च स्वयं समाधानम् अन्वेषयेत्, पुनश्च अधीतस्य पाठस्य स्थिरीकरणम्, एतेषु न किमपि। गृहकार्यप्रदानस्य प्रत्येकम् एकं कार्यं भवति शिक्षकस्य, अतः गृहकार्यं वयं किमर्थं दद्मः? यदि छात्रः किं गृहं गत्वा छात्रः पूर्णरूपेण कार्यरतः भविष्यति तदर्थं दद्मः, अथवा प्रश्नस्य समाधानं सः कथं करिष्यति तदर्थं वयं दद्मः, अथवा यद् वयम् अध्ययनं कुर्मः, यद् वयं पाठयामः तत्सर्वं तस्य सविधे स्थिररूपेण भवतु इति तदर्थं दद्मः। अतः एकवारं सर्वेषां चिन्तनीयम्, एतदस्य उत्तरं विचिन्त्य एव दातव्यम्। अहमपि उत्तरम् अत्र वदामि। वयं गृहकार्यं किमर्थं दद्मः? यत् अधीतस्य पाठस्य स्थिरीकरणं, यद् वयं पाठितवन्तः तत्सर्वं छात्रस्य सविधे स्थिररूपेण भवतु, तदर्थमेव वयं गृहकार्यं दद्मः। अनेन छात्रः स्वयं गृहं प्रति गच्छति, तत्र गृहं प्रति गत्वा प्रश्नस्य समाधानं स्वयं करोति। अनेन वयं यत् किमपि पाठितवन्तः तत्सर्वं तस्य शरीरे आदिनम् आवर्षं यावत् भवति। अतः समीचीनविकल्पः अधीतस्य पाठस्य स्थिरीकरणं। द्रुतपठनस्य महत्त्वपूर्णपदमस्ति। द्रुतपठनस्य महत्त्वपूर्ण अङ्कः कः? सस्वरवाचनं, मौनपाठनम्, उच्चारणाभ्यासः, वर्तन्यभ्यासः। वयं द्रुतपाठस्य महत्त्वपूर्णपदं किम् अस्ति, महत्त्वपूर्णभागं किम् अस्ति, अथवा द्रुतपाठः कस्य पदस्य एव अंशः अस्ति, एवमपि कश्चन प्रश्नः अपि आगन्तुम् अर्हति। सस्वरवाचनं वा मौनपाठनम्, उच्चारणाभ्यासः, वर्तन्यभ्यासः। उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये अपि लिखितुम् अर्हन्ति। एतस्य उत्तरं भवति द्रुतपाठनं मुख्यतः मौनपाठनस्य एव अंशः भवति। यतोहि मौनपाठनं भवति त्रिविधम्। एकं भवति द्रुतपाठनं, पुनश्च द्रुतपाठनात् परमस्ति सामान्यपठनम्, अग्रे अस्ति पुनः गम्भीरपठनम्। एवं प्रकारेण मौनपाठनं त्रिविधं भवति। एकं भवति द्रुतपाठनं, गम्भीरपाठनं, पुनश्च सामान्यपाठनम्। अतः अत्र समीचीनं विकल्पः भवति मौनपाठनं। मौनपाठनाय वयं किं छात्रान् यत् किमपि दद्मः, आदेशं दद्मः, तत्र छात्रः शब्दं न कृत्वा एव मौनेन पठति। अग्रिमं प्रश्नं प्रति गच्छामः। अग्रिमः प्रश्नः अस्ति, प्रारम्भिकस्तरस्य छात्राः मुख्यरूपेण किं पठनम् इच्छन्ति? प्रारम्भिकस्तरे अर्थात् बाल्यस्तरे, प्राथमिकस्तरे छात्राः किं पठितुम् इच्छन्ति? नाटकम्, उपन्यासं, समाचारपत्रम्, अन्ते कथा। प्रारम्भिकसमये छात्राः किं पठितुम् इच्छन्ति? अत्यन्तः सरलः प्रश्नः एव अस्ति। यदा वयमपि छात्राः आसन्, शिशुः आसन्, तदा वयं किं पठितुम् इच्छामः स्म? तदा तु वयं नाटकः, उपन्यासः, समाचारपत्रम् इत्यादि पठितुं न इच्छामः स्म। तदा अस्माकं रुचिः कुत्र आसीत्? तदा तु अस्माकं रुचिः कथासु आसीत् एव। वयं तदा कथाः एव पठितुम् इच्छामः स्म। अतः अत्र सम्यक् विकल्पः भवति कथाम् इति। अग्रिमः प्रश्नः, बलघातात् इति कदा प्रयुक्तः दृश्यते? बल आघातः कदा प्रयोगः दृश्यते? किञ्चित् अत्र स्पष्टतां करोमि। बलाघात इति शब्दस्य कः अर्थः भवति? बलघात अर्थात् यदा वयं पठामः तदा कदाचित् विरामचिह्नः आगच्छति चेत् तत्र किं कुर्मः, वयम् एकक्षणं स्थित्वा एव अग्रे पुनश्च पठामः। अतः बलाघातः कुत्र आवश्यकता भवति?
गहनपठने मौखिक अभिव्यक्त्यां लिखित अभिव्यक्त्यां मौखिकपठने मौनपठने क्षम्यताम् अत्र समीचीनम् उत्तरं भवति। ये जानन्ति उत्तरं लिखितुम् अर्हन्ति। अस्माकं बलघातं कदा आवश्यकता भवति। अत्र सम्यक् उत्तरं भवति मौखिक अभिव्यक्त्यां। यदा अस्माकं मौखिक अभिव्यक्तिः भवति तदा किं भवति बलाघातप्रयोगः भवति। यदा मौखिकरूपेण वयं यत् किमपि वदामः तत्र किं भवति कुत्रचित् विरामचिह्नम् आगच्छति तत्र वयम् एकक्षणं निवसामः तिष्ठामः। अतः मौखिक अभिव्यक्त्याम् एव विरामचिह्नस्य किं बलाघातस्य प्रयोगः भवति। यतोहि लिखितक्षेत्रे तु न भवति। मौनक्षेत्रे बलाघातस्य आवश्यकता न भवति। अतः मौखिक अभिव्यक्ति अर्थात् भाषणकाले भवतु पुनश्च पाठनकाले भवति। शिक्षकः यदा पाठयति तदा भवतु अथवा यदा वयं भाषणं दद्मः तस्मिन् काले एव बलाघातस्य आवश्यकता भवति। अतः समीचीनम् उत्तरं भवति मौखिक अभिव्यक्त्याम् इति। वस्तुनिष्ठपरीक्षायाः प्रकाराः भवन्ति। यदस्माकं वस्तुनिष्ठपरीक्षा अस्ति तस्य प्रकाराः के एतेषु अधस्तनेषु कः एव वस्तुनिष्ठपरीक्षायाः अंशः वर्तते। बहुसमाधानप्रश्नः रिक्तस्थानपूरणं सत्यासत्यनिर्णयः। प्रायः अयं प्रश्नस्य अभ्यासः अहं पूर्वमेव कृतवान्। उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। वस्तुनिष्ठपरीक्षायाः प्रकाराः भवन्ति बहुसमाधानयुक्तप्रश्नः अर्थात् मल्टिपल् चाय्स्। पुनश्च अस्ति अग्रे रिक्तस्थानपूरणं फिलिङ्ग् द ब्लाङ्क्स्, सत्यासत्यनिरूपणम् अर्थात् ट्रू एण्ड् फाल्स्। एते सर्वे एव वस्तुनिष्ठपरीक्षायाः अंशाः वर्तन्ते। अतः अत्र सम्यक् उत्तरं भवति उपयुक्ताः सर्वे इति। अग्रे पुनः गच्छामः अग्रिमं प्रश्नं प्रति। प्रश्नः एवं वर्तते पद्यशिक्षणस्य कस्मिन् विधौ प्रश्नः व्याकरणसम्बन्धितः भवति। पद्यशिक्षणे कस्यां विधे किं भवति ये प्रश्नाः आगच्छन्ति ते प्रश्नाः व्याकरणशिक्षणाय एव प्रयोगः भवति। पद्यशिक्षणविषये सामान्य स्पष्टतां करोमि। पद्यशिक्षणं भवति विधिद्वारा एव भवति। यथा एकः अस्ति खण्डान्वय अनन्तरमेकम् अस्ति दण्डान्वय इति। अतः एतयोः मध्ये कया पद्धत्या यदा वयं पद्यं पाठयामः तदा किं भवति व्याकरणज्ञानस्य अपि प्राप्तं भवति। व्याकरणम् अपि तत्र छात्राः जानन्ति। अत्र विकल्पाः चत्वारः सन्ति दण्डान्वय खण्डान्वय भाष्यविधौ तुलनाविधौ एवं प्रकारेण चत्वारः विकल्पाः सन्ति। सम्यक् उत्तरम् अत्र भवति दण्डान्वयविधिद्वारा। यदा वयं दण्डान्वयविधिद्वारा किं पद्यं पाठयामः तदा छात्राः अधिकतया आनन्देन साकं किं कुर्वन्ति अस्माकं विषयं शृण्वन्ति। तत्र अस्माकं किं भवति व्याकरणसम्बन्धीयप्रश्नान् अपि वयं तत्र पृच्छामः। अतः अत्र सम्यक् उत्तरं भवति दण्डान्वयविधिः इति। सूत्रं कतिविधः भवन्ति। यत् सूत्राणि सन्ति ते कतिविधः वर्तन्ते द्विविधः षड्विधः त्रिविधः पञ्चविधः। ये उत्तरं जानन्ति कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। यदस्माकं सूत्रमस्ति ते च स च वर्तते षड्विधयः। पाणिनिः स्वस्य व्याकरणपुस्तके एव लिखितवान् सूत्राणि षड्विधः। यथा षड्सूत्राणां विषये अपि वदामि अहं। संज्ञासूत्र प्रारम्भिक अस्ति संज्ञासूत्र। द्वितीय आगच्छति परिभाषासूत्र। कदाचित् एतादृशः विकल्प बहु कठिनाः प्रश्नाः भवितुम् अर्हन्ति। सूत्र परिभाषासूत्र पुनश्च विधि अग्रे आगच्छति विधि। तृतीये चतुर्थे आगच्छति नियमः। पञ्चमे आगच्छति अतिदेशः। कदाचित् अत्र भवन्तः द्रष्टुमपि न पारयन्ति अतिदेशः। अन्ते आगच्छति अधिकारः इति। अन्ते अस्ति अधिकारः। पुनरेकवारं स्पष्टतां करोमि। संज्ञा परिभाषा विधि नियम अतिदेश अधिकार एवं प्रकारेण सूत्राणि षड्विधय वर्तन्ते। अग्रिमः प्रश्नः प्रोफेसर् बेस्ट महोदयेन का विधि प्रतिपादिता। प्रोफेसर् बेस्ट महोदय कस्याः विधेः एव प्रणेता वर्तते। प्रत्यक्षविधि व्याकरणविधि पाठ्यपुस्तकविधि व्याख्यानविधि। प्रोफेसर् बेस्ट महोदय किञ्चित् एतेषां विधीनां विषये चर्चां करोमि। प्रत्यक्षपद्धति प्रोफेसर् वकील् महोदय एव प्रत्यक्षपद्धत्या एव आरम्भं करोति। तथैव व्याकरणपद्धतिविषये
व्याकरणपद्धतिविषये आरम्भं करोति रामकृष्णगोपालभण्डारकरः। व्याकरणपद्धत्याः एव किं स्रष्टा वर्तते। पाठ्यपुस्तकविधि अत्र सम्यक् उत्तरं भवति पाठ्यपुस्तकविधि। पाठ्यपुस्तकविधेः एव उद्भावनं प्रोफेसर् बेस्ट् महोदय एव कृतवान्। यतोहि अन्येषां पद्धत्याः प्रयोगः प्रोफेसर् वकील् महोदय, व्याकरण अनुवादपद्धति रामकृष्णगोपालभण्डारकर महोदयः व्याकरण अनुवादपद्धत्या एव आरम्भं करोति। तो पाठ्यपुस्तकविधेः आरम्भः अंग्रेजानां भारतागमनात् परमेव एषा पद्धति भारते प्रचलिता पाठ्यपुस्तकविधिः इति। कश्चन प्रश्नः अपि भवितुम् अर्हति पाठ्यपुस्तकपद्धत्याः स्रष्टा कः इति। अस्तु, इदानीं पश्यामः पद्यशिक्षणस्य उद्देश्यं किम् अस्ति। पद्यशिक्षणस्य उद्देश्यं किं? सूत्रीकरणम्, अभिनयः, विचारविश्लेषणः, भावसौन्दर्यः। सरलः प्रश्नः एव। पद्यशिक्षणस्य अस्माकं लक्ष्यं वर्तते रसानुभूति तथा च भावसौन्दर्यः। अत्र रसानुभूति इति विकल्पः नास्ति, अतः वयमत्र भावसौन्दर्यः इति अपि लिखितुम् अर्हामः। अग्रे गच्छामः अग्रिमं प्रश्नं प्रति। गद्यशिक्षणं कतिधा? यद् वयं गद्यं पाठयामः सा गद्यम् अथवा तद् गद्यं कतिविधं वर्तते? द्विविधः, त्रिविधः, पञ्चधा, सप्तधा। किञ्चित् इतोपि अत्र स्पष्टतां करोमि। गद्यशिक्षणं भवति द्विधा, यथा कथा पुनश्च आख्यायिका। एतयोः द्वारा एव अस्माकं गद्यशिक्षणं प्रचलति, अतः गद्यशिक्षणं भवति द्विविधा। अग्रिमं प्रश्नं प्रति गच्छामः। गद्यशिक्षण कतिधा? एतत् अभवत् एव। अग्रिमं प्रश्नः वर्तते आगमनविधेः अन्तिमं सोपानं किम् अस्ति? आगमनविधि विषये किञ्चित् इतोपि स्पष्टतां करोमि। आगमन अर्थात् आरोह पद्धति, निगमन अर्थात् अवरोह पद्धति। अतः आगमनविधेः अन्तिमं सोपानं किं? तथैव तत्र आगमनविधिविषये किञ्चित् स्पष्टतां करोमि। आगमनविधेः प्रारम्भिकसमये सोपानं भवति उदाहरणं, द्वितीयं भवति निरीक्षणं, तृतीयं भवति अनन्तरम् अस्ति निरीक्षणं, अनन्तरम् अस्ति नियमनिर्धारणं, पुनश्च अन्ते अस्ति मूल्याङ्कनं वा निरीक्षणम् इति। एवं प्रकारेण आरोहपद्धति वा आगमनपद्धति चलति। अतः अत्र प्रश्नः अस्ति आगमनविधेः आगम इति आगमन इति भवति। आगमविधेः अन्तिमं सोपानं किम् अस्ति? आगमनविधेः अन्तिमं सोपानं वर्तते परीक्षणम् इति। परीक्षणं वा मूल्याङ्कनं भवति एव। अग्रिमं प्रश्नं प्रति गच्छामः। उच्चारणधाराप्रवाहः केन विधिना कर्तुं शक्यते? धाराप्रवाहरूपेण कश्चन वक्तुम् इच्छति, तस्य कृते का व्यवस्था भवेत् एव अस्माकं शिक्षणस्तरे? व्याकरण अनुवादविधि न, यतोहि व्याकरण अनुवादविधिद्वारा विषय अनुवादितं भवति, अनुदीतं भवति। अतः अनया पद्धत्याः छात्राणां लाभः भवितुं न अर्हति। सूत्रविधि एषा अपि विधि सम्यक् न चलति। पुनश्च अस्ति प्रत्यक्षविधि। प्रत्यक्षविधि तु वयं जानीमः। प्रत्यक्षविधिद्वारा किं भवति? संस्कृतं संस्कृतेनैव पाठनं भवति। अतः शब्दान् श्रुत्वा एव सः स्वस्य स्मरणे स्थापयति, अनन्तरं सः वदति। अतः सः अग्रिमकाले धाराप्रवाहरूपेण संस्कृतं भवतु अथवा ओडियाभाषां सः धाराप्रवाहरूपेण वक्तुम् अर्हति। अतः अत्र सम्यक् उत्तरं भवति प्रत्यक्षपद्धतिः इति। दण्डान्वयपद्धतिविषये अपि किञ्चित् वदामि। दण्डान्वयपद्धतिः वर्तते पद्यशिक्षणाय। अत्र किं भवति? प्रश्नोत्तरद्वारा चलति। अत्रापि छात्राः धाराप्रवाहरूपेण वक्तुं न अर्हन्ति, अतः सम्यक् उत्तरं भवति प्रत्यक्षपद्धतिः। अग्रिमः प्रश्नः। संस्कृत अध्यापनस्य श्रव्यदृश्यसाधनं विद्यते। श्रव्यदृश्य अर्थात् यत्र वयं विषयान् द्रष्टुं शक्नुमः, पुनश्च विषयान् पाठयितुमपि शक्नुमः, नाम श्रोतुं शक्नुमः, द्रष्टुं शक्नुमः, तादृशी का व्यवस्था अस्ति इति प्रश्नः अस्ति। चत्वारः विकल्पाः सन्ति। प्रतिकृतिः, श्यामपट्टः, दूरदर्शनं, ध्वनिलेखः, ध्वन्य अभिलेखः। अतः सम्यक् उत्तरम् अत्र भवति दूरदर्शनम् इति। दूरदर्शनमेव अत्र सम्यक् उत्तरं भवति। यतोहि प्रतिकृतिः चित्रं भवति, चित्रद्वारा तु केवलम् अस्माकं दर्शनं भवति, श्रवणं न भवति। श्यामपट्टेन अपि अस्माकं दर्शनं भवति, श्रवणं नास्ति।
ध्वनि अभिलेखः द्वारा अपि दर्शनं भवति। किं पाठनम् अथवा श्रवणं तु अस्माकं न भवति। अतः केवलं दूरदर्शनद्वारा एव वयं विषयान् श्रोतुं शक्नुमः, पुनश्च वयं वक्तुमपि शक्नुमः। अतः सम्यक् उत्तरम् अत्र भवति दूरदर्शनम् इति। अग्रिमः प्रश्नः, धातुना प्रत्ययस्य योगेन नूतन डैस् भवति। धातु प्लस् प्रत्यय एतयोः योगेन किं भवति? सरल उत्तरः पदस्य एव उत्पन्नः भवति। अग्रिमः प्रश्नः, नाम इत्यस्य इङ्ग्राजीरूपं किम् अस्ति? नाम इति शब्दस्य इङ्ग्राजीरूपं किं वर्तते? नामिन्, नेम्, नामिन्, नादीन्। अत्र सम्यक् विकल्पः भवति रूपं भवति नेम्, NAME इति भवति। NAME, नेम् इति भवति। अतः भवन्तः इतोपि किञ्चित् अभ्यासं कुर्वन्तु। वयं पुनः मिलामः आगामिदिवसे। तावत्पर्यन्तं विरमामि। जयतु संस्कृतं, जयतु भारतं, वन्दे मातरं। धन्यवादः।